महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशं सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते। महामोहस्तेन व्यतिकरभयात् इस् अ काम्पौण्ड् वर्ड् भास् महाप्रणः महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं क्ष इस् महाप्रणः स्वस्मिन् निजजनमनोरत्नम् इस् अ काम्पौण्ड् वर्ड् अनिशं निजजनमनोरत्नमनिशं महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशं सरागस्य इस् अ काम्पौण्ड् वर्ड् उद्रेकात् सरागस्योद्रेकात् बिकास् आफ् सन्धि सततमपि कामाक्षि तरसा किम् एवं किमेवं पादः असौ पादोऽसौ बिकास् आफ् सन्धि किसलयरुचिम् इस् अ काम्पौण्ड् वर्ड् चोरयति किसलयरुचिं चोरयति बिकास् आफ् सन्धि अनुस्वर चेञ्जस् टु न्यूदर् ते सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते। महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशं सरागस्योद्रेकात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते। सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्य श्रान्तं हृदयशुकपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धीथास्तव पदयुगी पञ्जरपुटे। सदा स्वादुङ्कारं विषयलहरीशालिकणिकाम् इस् अ काम्पौण्ड् वर्ड् स्वादुङ्कारं विषयलहरीशालिकणिकां बिकास् आफ् सन्धि अनुस्वर चेञ्जस् टु द नेसल् आफ् व समास्वाद्य श्रान्तं हृदयशुकपोतम् इस् अ काम्पौण्ड् वर्ड् जननि हृदयशुकपोतं जननि बिकास् आफ् सन्धि अनुस्वर चेञ्जस् टु न्यूदर् मे सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्य श्रान्तं हृदयशुकपोतं जननि मे कृपाजाले इस् अ काम्पौण्ड् वर्ड् फालेक्षणमहिषि इस् अ काम्पौण्ड् वर्ड् भा इस् महाप्रणः कामाक्षि रभसात् भास् महाप्रणः गृहीत्वा रुन्धीथाः धा अन्थार् महाप्रणः विसर्ग चेञ्जस् टु स तव रुन्धीथास्तव बिकास् आफ् सन्धि पदयुगी पञ्जरपुटे इस् अ काम्पौण्ड् वर्ड् कृपाजाले फाले क्षणमहिषि कामाक्षि रभसात् गृहीत्वा रुन्धीथास्तव पदयुगी पञ्जरपुटे। सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्य श्रान्तं हृदयशुकपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धीथास्तव पदयुगी पञ्जरपुटे।